सुवामेतानि हवीतुम् सुभवन्ति एतावन्तो वै देवानागम् सवाः तगेवास्मै सवान् प्रयच्छन्ति तगेनगुम् सुवन्ते अग्निदेवैनम् गृहपतीनागुम् सुवदे सोमो वनस्पतीनाम् रुद्रः पशूनाम् बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानाम् मित्रः सत्यानाम् वरुणो धर्मपतीनाम् एतदेव सर्वम् भवति सविता त्वा प्रसवानागुम् सुमदामिति हस्तम् गृह्णाति प्रसूत्यै ये देवादेव सुपस्थेत्याह यथा यजुरेवैतत् महते क्षत्राय महत आधिपत्याय महते जानराज्यायेत्याह आशिषमेवैतामाशास्ते केशवो भरता राजा सोमोऽस्माकम् ब्राह्मणानागुम् राजेत्याह तस्मात् सोमराजानो ब्राह्मणाः प्रदित्यन्नाम राज्यमधायीत्याह राज्यमेवास्मिन् प्रतिदधाति स्वान्तनुमम् वरुणोऽधिश्रेदित्याह वरुणसवमेवावरुन्धे शुचेर्मित्रस्य वृत्त्या भूमेत्याह शुचिमेवैनम् वृत्तिम् करोति अमन्महिमहदर्गस्य नामेत्याह मनुतयेवैनम् सर्वे व्राता वरुणस्य भूवन्नित्याह सर्वौ व्रातमेवैनम् करोति विमित्रये वैरराजिमतारीदित्याह अराजुमेवैनम् तारयति असौषुतन्ते यज्ञया ऋतेनेत्याह सुरयत्येवैनम् विस्तृतो जरिमानन्न आवित्याह आयुरेवास्मिन् दधाति द्वाभ्याम् विमृष्टे दिवाद्विजमानः प्रतिष्ठित्यै अग्ने सोमीयस्य चैकादशकपालस्य देवसुभाञ्च हविषामग्नये सृष्टकृतेनपपद्यते देवताभिरेवैनमुभयतः परिगृह्णाति विष्णुक्रमान् क्रमते विष्णुरेव भूत्वेमान् लोकानभिजयति अर्थेतस्थेति जुहोति आहुत्यैवेनानिष्क्रिय गृह्णाति अथो हविष्कृतानामेवाभिभृतानाम् गृह्णाति वहन्तीनाम् गृह्णाति एतावा अपागुम् राष्ट्रमेवास्मै गृह्णाति अथो श्रियमेवैनमभिवहन्ति अपाम् प्रचरसीत्याह विचनमेवागः वृषाः सूर्मिरित्याह ऊर्मिमन्तमेवैनम् करोति वृषसेनोऽसीत्याह सेनामेवास्पृशग्गस्यति प्रचक्षितस्थेत्याह एतावा अपाम् विषः विषमेवास्मै परियूहति मरुतामोजस्थेत्याह अन्नम् वै मरुतः अन्नमेवावरुन्धे सूर्यवर्चसस्थेत्याह राष्ट्रमेव वर्चस्यकः सूर्यप्रजसस्थेत्याह सत्यम् वा एतत् यद्वर्षति अनृतयदातपधिवर्षति सत्यानृते एवावरुन्धे नैनकम् सत्यानृते उदिते हिग्स्तः एवम् वेद मान्दास्थेत्याह राष्ट्रमेव ब्रह्मवर्चस्यकः आशास्थेत्याह राष्ट्रमेव वश्यकः षट्परीस्थेत्याह पशवो वै षट्परीः पशूनेवावरुन्धे विश्वभृतस्थेत्याह राष्ट्रमेव पयस्यकः जनभृतस्थेत्याह राष्ट्रमेवेन्द्रियाव्यकः अग्नेस्तेजस्यास्थेत्याह राष्ट्रमेव तेजस्यकः अपामोषधीनागुणस्थेत्याह राष्ट्रमेव मधव्यमकः सारस्वतम् ग्रहम् गृह्णाति एषा वा अपाम् पृष्ठम् यत्सरस्वती पृष्ठमेवैनकम् समानानाम् करोति षोडशभिर्गृह्णाति षोडशकलो वै पुरुषः यावानेव पुरुषः तस्मिन् वीर्यम् दशाति षोडशभिर्जुहोति षोडशभिर्गृह्णाति द्वात्रिंशत्सम्पद्यन्ते द्वात्रिंशदक्षरानुष्टुके भागनिष्टुप्सर्वाणि छन्दागुंसि वाचैवैनकम् सर्वेभिश्छन्दोभिरभिषिञ्चति देवीरापः सम्मधुमदेर्मधुमदेभिसृज्यध्वमित्याह ब्रह्मणैवैनाः सकम् सृजति अनाशिष्टाः सीदतेत्याह ब्रह्मणैवैनाः साधयति तलाहोदृष्टियम् ब्राह्मणाच्छकुंसिश्च साधयति आग्नेयो वै होता ऐन्द्रो ब्राह्मणाच्छकुंसि
तेजसा जीवेन्द्रियेण च भेदो राष्ट्रम् परिगृह्णाति हिरण्येनोत्पुणाति आहुत्यैः पवित्राभ्यामुत्पुणम् दिव्यावृत्यै शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति अनिषष्टमसीत्याह अनिषष्टगृह्येतत् वाचो बन्धुरित्याह वाचो ह्येषबन्धुः तपोजा इत्याह तपोजा ह्येतत् सोमस्य दात्रमसीत्याह सोमस्य ह्येतद्दात्रम् शुक्रावः शुक्रेणोत्पुनामीत्याह शुक्राह्यापः शुक्रकम् हिरण्यम् चन्द्राश्चन्द्रेणेत्याह चन्द्राह्यापः चन्द्रकम् हिरण्यम् अमृता अमृतेनेत्याह अमृताह्यापः अमृतकम् हिरण्यम् स्वाहा राजसूयायेत्याह राजसूयाय ह्येनावत्पुनाति समादोऽद्युम्निरोद्ययेता इति वारण्यर्चा गृह्णाति वर्णसमेवावरुन्धे एकया गृह्णाति एकथैव यजमाने वीर्यम् दधाति क्षत्रस्योऽल्पमधि क्षत्रस्य योनिरसीतार्प्यम् चोष्णीषम् च प्रेच्छति योनित्वाय एकशतेन गर्भवम् जीवैः पवयति शतायुर्वै पुरुषश्चर्यः आत्मैकशतः यावानेव पुरुषः तस्मिन् वीर्यम् दधाति तद्ध्यासयति इन्द्रियमेवावरुन्धे उदुम्बरमासयति अन्नाद्यस्यावरुद्ध्यै षष्ठान्यासयति सुराबलिमेवैनम् करोति आवितयेता भवन्ति आवितमेवैनम् गमयन्ति अग्निरेवैनम् कालिहवत्येनावति इन्द्र इन्द्रियेण पूषा पशुभिः पित्रावरुणौ प्राणापानाभ्याम् इन्द्रो वृत्ताय वज्रमुदयच्छत् तदिवमलिखत् सोऽहर्यन्नः पन्था अभवत् साविन्देद्या वा पृथिवी धृतव्रते विद्या वा पृथिवी उपाधावत् साभ्यामेव प्रसूत इन्द्रो वृत्ताय वज्रम् प्राहरत् साविन्देद्या वा पृथिवी धृतव्रते इतिहाः आभ्यामेव प्रसूतो यजमानो वज्रम् भ्रातुर्याय प्रहरति आविन्नादेर्विजतर्विश्वरूपीत्याह इयम् वै देर्विजतर्विश्वरूपी अस्यामेव प्रतिष्ठति आविन्नोऽयमसा वा पुष्यायिनोऽस्याम् विश्वस्मिन् राष्ट्र इत्याह विषयवेनकम् राष्ट्रेण समर्थयति महते क्षत्राय महताधिपत्याय महते जानराज्यायेत्याह आशिषवेवैतामाशास्ते एषवो भरता राजा सोमोऽस्माकम् ब्राह्मणानागम् राजेत्याह तस्मात् सोमराजानो ब्राह्मणाः इन्द्रस्य वज्रोऽशिवार्धर्घैरिधनुः प्रयच्छति विजित्यै शत्रुवासनाश्चेतीषून् शत्रूनेवास्य बाधन्ते पातमा प्रत्यञ्चम् पादमादर्यञ्चम् अन्वञ्चम् मा पादेत्याह तिस्रो वैशरव्याः हृदीचेतरस्य मौजी आभ्ययेवैनम् पान्ति विद्भो मा पादेत्याह दिग्भयेवैनम् पान्ति विश्वाभ्योमानाष्ट्राभ्यः पादेत्याह अपरिमिता देवैनम् पान्ति हिरण्यवर्णा वृषसाम् विलोकयित्तृष्टुभा बाहू गृह्णाति इन्द्रियम् वै वीर्यम् दृष्टुले इन्द्रियमेव वीर्यमुपरिष्टादात्मम् धत्ते दिशोऽव्यास्थापयति दिशामभिजित्ये यदनुप्रक्रामेत् अभिदिशोदियेत् उत्तमाद्येत् मनसानुप्रक्रामति अभिदिशोदयति अनोन्माद्यते समिधमातिष्ठेत्याह तेजमेवावरुन्धे उग्रामातिष्ठेत्याह इन्द्रियमेवावरुन्धे विराजमातिष्ठेत्याह अन्नाद्यमेवावरुन्धे उदीर्यमातिष्ठेत्याह पशूनेवावरुन्धे ऊर्ध्वामातिष्ठेत्याह स्वर्गमेव लोकमभिजयति अनोद्विहीते स्वर्गस्य लोकस्य समष्ट्यै मार्दयेन भवति अन्नम् वै मरुतः अन्नमेवावरुन्धे एकविंशतिकपालो भवति प्रतिष्ठित्यै योरण्येन वाक्यो गणः तम् मध्यतमुपदधाति ब्राह्म्ये एव पशुभिरारण्यान् पशून् परिगृह्णाति तस्मात् ब्राह्म्ये पशुभिरारण्याः पशवः परिगृहीताः
ऋषर्वेण्यः अभ्यशिक्ष्यत तराष्ट्रन्नाभूते तवेदानि पार्थान्यपश्यते आन्यजुहोते तैर्वैतराष्ट्रमभवते यत्पार्थानि विहोति राष्ट्रमेव भवति वायुस्पुत्रम् पूर्वेदामुत्तमम् भवति ऐन्द्रमुत्तरेदाम् प्रथमम् ब्रह्मदैवास्मै क्षत्रम् च समेति ददाति असो ब्रह्मन्नेव क्षत्रम् प्रतिष्ठापयति षट्पुरस्तादभिषेकस्य जुहोति षड्परिष्ठात् द्वादश सम्पद्यन्ते द्वादशमासाः संवत्सरः संवत्सरः खलु वै देवानाम् पूः देवानामेव पुरम् मध्यतो व्यवसर्पति तस्य न कुतश्च नोपाव्याधो भवति भूतानामवेर्जुहोति अत्रात्र वै मृत्युर्जायते यत्र यत्रैव मृत्युर्जायते तदेवैनमवैजते तस्मात् सर्वमायुरेति सर्वे यस्य मृत्युवो वेष्टाः तस्मात् जानो नाभिजर्दवे प्रत्यगेणोऽभिजानस्तृमुदे सोमस्य त्रिषदसितमेवमेत्रिषद्भोजादिशार्दूलकर्मोपस्थिनादि एव सोमे त्रिषिः याशार्दूले तामेवावरुन्धे मृत्योर्वा एष वर्णः यच्छार्दूलः अमृतकमुहिरण्यम् अमृतमसि मृत्योर्वा काशीर्हिरण्यमुपास्यति अमृतमेव मृत्योरन्तर्धत्ते शतमानम् भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति युद्योन्मापादीत्युपरिष्टादशनिदधाति जगत एवास्मै सन्मदधाति अवेष्टादन्तसूकानि क्रीडपुंसीलेन विद्यते दन्तसूकानेवावेदते तस्मात् दन्तसूकादपुंसुकाः निरस्तन्नमुचयस्य नैतिलोहिताय संनिरस्यति वाग्मानमेव नमुचिन्निरपदयते प्राणा आत्मनः पूर्वविशित्स्यादित्याहो सोमो राजावरुणः देवासन्वसुमश्चर्ये ते देवादिकम् सुबन्धान् ते प्राणकम् सुबन्धामित्याह प्राणानेवात्मनः पूर्वानभिषिञ्चति यद्ब्रूयात् अग्ने स्वातेजसाभिषिञ्चामीति एतस्यैव स्यात् दुष्कर्मादु भवेत् सोमस्य त्वाद्युम्नेनाभिषिञ्चामीत्याह सौम्यो वै देवतया पुरुषः स्वयैवैनम् देवतयाभिषिञ्चति अग्नेस्तेजसेत्याह एतदेवास्मिन् दधाति सूर्यस्य वर्चसेत्याह वर्चदेवास्मिन् दधाति इन्द्रस्येन्द्रियेत्याह इन्द्रियमेवास्मिन् दधाति मित्रावर्णयोर्वीर्येणेत्याह वीर्यमेवास्मिन् दधाति मरुधामोजसेत्याह ओजेवास्मिन् दधाति क्षत्राणाम् क्षत्रपतिरसेत्याह क्षत्राणामेवैनम् क्षत्रपतिम् करोति अतिदिवस्पाहेत्याह अत्यन्यान् पाहेति वा वेदताः अभाववर्त्रम् धरावतीत्याह राष्ट्रमेवास्मिन् ध्रुवमकः उच्छेषणेन जुहोति उच्छेषणभागो वै रुद्धः भागधेयेनैव रुद्रम् निरपदयते उदम् पुनश्चाग्नेर्जुहोति एषा वै रुद्रस्य दिगे स्वायामेव दिशि रुद्रम् निरपदयते रुद्रयत्य क्लीपरन्नामेत्याह यद्वास्य क्लीपरन्नाम तेन वा एषहिरस्ति यगुहिनस्ति तेनैवेणगुम् सहसमयति तस्मै हुतमसीमेष्टमसीत्याह यमा देवास्य मृत्युमोयते प्रजापतेन त्वजेतान्यस्य गृहे जुहुयात् यान् कामयेत राष्ट्रमस्यै प्रजा स्यादिति राष्ट्रमेवास्यै प्रजा भवति वर्णमयेनाभ्यर्यभिषिञ्चति ब्रह्मवर्तसमेवास्मिन् दधाति औदुम्बरेण राजिन्यः ऊर्जमेवास्मिन्नन्नाद्यम् दधाति आश्वत्थेन वैश्यः विषमेवास्मिन् पुष्टिम् दधाति नैयग्रोधेन जन्यः मित्रान्येवास्मै कल्पयति अथो प्रतिष्ठित्यै इन्द्रस्य वज्रोजिमात्रघ्नैतिरसमुपावहनविविदित्यै मित्रावर्णयोस्त्वा प्रशास्त्वा सुशिराविनग्नेत्याह
ब्रह्मणैवैनम् देवताभ्याम् युनक्ति वृष्टिवाहिनीम् युनक्ति वृष्टिवाहिनी वै देवर्षः देवर्षमेवास्मै युनक्ति त्रयोश्वा भवन्ति रथश्च वृक्षः दोषो ज्येष्ठसार्थी यत्सम्पद्यन्ते यद्वार्धवः ऋतुषेवैनम् युनक्ति विष्णुक्रमान् क्रमते विष्णुरेव भूतेमान् लोकानभिजयति यः क्षत्रियः प्रतिहितः सोऽन्वारभते राष्ट्रमेव भवति विष्णुभान्वारभते इन्द्रियम् वै कृष्णुजे इन्द्रियमेव यजमाने दधाति मरुताम् पृथुवेणेत्याह मरुद्भिरेव प्रसूनमुच्चैति आप्तम् मन इत्याह यदेव मनसैप्सीत् तदा वदेत् तान्यम् जिनाति अनाहाकान्तरेवाक्रमते विभागेशेन्द्रियेण वीर्येण लभ्यते यो राजन्यम् जिनाति स्वभमिन्द्रियेण वीर्येणेत्याह इन्द्रियमेव वीर्यमात्मम् धत्ते शूनाम् मन्यसुरमे मन्यद्भोजादिपाराभिमानावमन्दरे पशूनाम् वा एष मन्यः यद्वदासः तेनैव पशूनाम् मन्यमात्मम् धत्ते अभिवायकम् शिशुवाणम् कामयते तस्येश्वरेन्द्रियम् वीर्यमादातोः बालाही बाणः उपमुञ्चते तस्या एवान्तर्धत्ते इन्द्रियस्य वीर्यस्यानात्ते नमो मात्रे पृथिव्यादित्याहाहिगुंसायै येतस्याविरस्यायुम् मेधेहीत्याह आयुरेवात्मम् धत्ते ऊर्ध्वस्योर्जम् मेधेहीत्याह ऊर्ध्वमेवात्मम् धत्ते युगशिवर्तो शिवर्तो मगिधेहीत्याह वर्त एवात्मम् धत्ते एकथा ब्रह्मण उपहरति एकथैव यजमानायोर्जम् वर्चो दधाति अथविमोचनीयाजुहोति प्रतिष्ठित्यै त्रयोश्वा भवन्ति अतश्च दुःखः तस्मात् चतुर्जुहोति ऋतुभोक्तः प्रतिष्ठेताम् समानम् लोकवीयाताम् समाहनेन समादधाति सुवर्गादेवैनम् लोकादन्तर्दधाति हंसस्तु चतुर्थ्यादधाति ब्रह्मणैवैनमुपावहरति ब्रह्मणा दधाति अधिक्षन्दसा दधाति प्रतिच्छन्दा वै सर्वाणि छन्दाकूजे सर्वेभिरेवैनम् छन्दोभिरादधाति वर्तमानेषा छन्दसा यदिच्छन्दाः यदिच्छन्दसा दधाति पष्णैवैनकम् समानानाम् करोति मित्रोऽसि वरुणोऽसीत्याह मैत्रम् वाहः वारुणी रात्रिः होरात्राभ्यामेवैनमुपावहरति मित्रोऽसि वरुणोऽसीत्याह मैत्रो वै दक्षिणः वारुणः सव्यः वैश्वदेव्यामिक्षाः स्वमेवैनो भागधेयमुपावहरति समहम् विश्वेर्देवैत्याह वैश्वदेव्यो वै प्रजाः पादेवाद्याः कुरुते क्षत्रस्य नाभिरक्षत्रस्य योनिभासनास्तिनाथयोनित्वाय यवनामासीदसुषामासीदेत्याह यथा विजुरेवेचते मात्वाहिगुंसेन्मामाहिगुंसेनित्याहाहिगुंसायै विषसादशतव्रतो वरुणः पश्चास्तादाम्राज्ञानसुकृतविद्याः साम्राज्यमेवैनकम् सुकृतम् करोति ब्रह्मादिब्रह्मादिसवितासत्यसुविद्याः सविताजमेवैनकम् सत्यसमम् करोति ब्रह्मा रघुराजम् ब्रह्मादीन्द्रोऽपि सत्यौदादित्याः इन्द्रमेवैनकम् सत्यौजसम् करोति ब्रह्मा रघुराजम् ब्रह्मासु मित्रोऽपि सुषेवयुक्त्याः मित्रमेवैनकम् सुषेवम् करोति ब्रह्मा रघुराजम् ब्रह्मासु वर्णोऽसु सत्यसम्मेत्याः वरुणमेवैनकम् सत्यसम्मानम् करोति सवितासु सत्यसवैत्याः गायत्रीमेवैतेनाभिव्याहरति इन्द्रोऽपि सत्यौजादित्याः दृष्टुपमेवैतेनाभिव्याहरति मित्रोऽपि सुषेवयुक्त्याः जगदीमेवैतेनाभिव्याहरति सत्यमेता देवताः सत्यमेताच्छन्दाकूजे सत्यमेवावरुन्धे वरुणोऽपि सत्यसर्वेभ्याः
अनुष्टुभमेवैतेनाभिव्याहरति सत्यानुदेवानुष्टुभ सत्यानुते वरुणः सत्यानुते देवावरुन्धे यैरगुम् सत्यानुते उदिते हृग्यस्तः एवम् वेद इन्द्रस्य मग्रोध्वात्रभेदिष्ठम् प्रयच्छति अद्यो वैस्पः अद्यैवास्मा अवरपरगुणन्त इति एवम् हि रच्छेदः यस्मा एतेरध्येयोः त्रिशोऽभ्येगुम् राजा भूति पञ्चाक्षान् प्रयच्छति एते वै सर्वेयाः अपराजायिनमेवैनम् करोति भोजनम् कुरुते परमे श्रीमायेतः यतो धनः परमामेवैनम् विश्वम् गमयति शुश्रोका सत्यराजा निर्ज्याः आसुरमेवैतापाशास्ते शोभनश्यमाख्यापयते वरुणपाशादेवैनम् मुञ्चति परश्शतम् भवति शतायुर्पुरुषश्शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति मारुतस्यैकविंशैकपालस्य वैश्वरेऽप्यैकामक्षाजाग्नये सृष्टिकृते समवर्त्यते देवताभिरेवैनम् भयतः परिगृह्णाति अपान्नत्रे स्वाहोर्जोणत्रे स्वाहाग्ने गृहपतये स्वाहेति तिस्राहुतेर्जुहोति प्रइमे लोकाः येष्वेव लोकेषु प्रतिष्ठति ॐ वरुणस्य सुषुमानस्य दशेन्द्रियम् वीर्यम् परापतते तत्सगुंसुर्धरुणसमसर्तते तत्सगुंसुमागुंसगुम् सत्त्वम् अग्निना देवेन प्रथमे हन्नमुक्तायन्ता सरस्वत्या वाचा द्वितीये सवित्रा प्रथमेन तृतीये ओष्णा चतुर्थे बृहस्पतिनावञ्चमे इन्द्रेण देवेन षष्ठे वरुणेन स्वया देवतया सप्तमे सोमेन राज्ञाष्टमे कृष्णारूपेण नवमे विष्णुना यज्ञेनाप्नोत् यत्सगुंसर्वा भवन्ति इन्द्रियमेव तद्वीर्यम् यजमानमाप्नोति पूर्वापूर्भावेर्भवति इन्द्रियस्य वीर्यस्यावरुद्धे पुरस्तादुपसतागुम् सौम्येन पुनर्वे सोमो वेदे दोषाः वेद एव दन्तशाति अन्तरात्वाष्ट्रेण वेद एव विदन्तष्टारूपाणि विकरोति उपरिष्टाद्वैष्णवेन यज्ञो वे विष्णुः यज्ञदेवान्तरः प्रतिष्ठति स्वामिमा एतत् कुर्वन्ति तत्सद्यो दीक्षयन्ति सद्यः सोमम् क्रीणन्ति पुनरिस्राम् प्रयच्छद्विनामित्वाय अञ्जलदस्सु वर्गम् लोकयन्तः अप्सुदेक्षातपशे प्रावेशयन् तत्पुण्डरीकमभवत् यत्पुण्डरिसृजाम् प्रयच्छति साक्षादेवदीक्षातपशे अवरुन्धे चतुर्मत्सरैः सोमम् क्रीणाति विशाक्षरा विराट् अन्नम् विराट् विराडेवान्नाद्यमवरुन्धे पुष्करा भवन्ति दत्त्वाय दशपेय भवति अन्नाद्यस्यावरुध्ये शतम् ब्राह्मणाः पिबन्ति शतायुः पुरुषस्येन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति सप्तदशज्ञस्तोत्रम् भवति सप्तदश प्रजापतिः प्रजापतेरात्यैः प्राकाशावद्भव्यमे ददाति प्रकाशमेवैनम् गमयति यजमुर्गात्रे वेवास्मै वासयति ऋक्मगुंहोत्रे आयुक्तमेवास्मावुन्नयति अष्टम् प्रस्तोनुप्रतिहर्तृभ्याम् प्राजापत्यो वाश्वः प्रजापतेरात्यैः द्वादशपष्ठोहेर्ब्रह्मणे आयुरेवावरुन्धे विशाम्मैत्रावरुणाय राष्ट्रमेव पश्यकः ऋषभम् ब्राह्मणाक्षकंसिने राष्ट्रमेवेन्द्रियाज्ञकः वासुजीनेष्टामोदुर्भ्याम् पवित्रे एवास्यैते स्थूर्यवाचितमच्छावाकाय अनन्तत एव वर्णमवेदते षड्वाहमग्नीधे पन्ध्यलुगालड्वान् पन्ध्यलग्नीन् पन्ध्येव वैर्यज्ञस्यावरुन्धे इन्द्रस्य सुषुपानस्य त्रेधेन्द्रियम् वीर्यम् परापतते भृगस्तुतीयम् भवत् श्रायन्तीयम् तृतीयम् सरस्वती तृतीयम् भार्गवो होता भवति
श्रायन्तेयम् ब्रह्मसामम् भवति वारवन्तेयमग्नित्वामसामम् सारस्वतेरपो गृह्णाति इन्द्रियस्य वीर्यस्यावरुद्धे श्रायन्तेयम् ब्रह्मसामम् भवति इन्द्रियमेवास्मिन् वीर्यग्निश्रयते वारवन्तेयमग्नित्वामसामम् इन्द्रियमेवास्मिन् वीर्यम् वारयति ईश्वरो वा एषदिशो नोन्मजितोः इन्दिशोऽनुव्यास्थापयन्ति दिशामगेष्टयो भवन्ति विक्ष्वेव प्रतिष्ठत्यनुन्मादाय पञ्चदेवता विदति पञ्चदिशः विक्ष्वेव प्रतिष्ठते अभिषो हविषविश्वामार्यस्तत्यमभिधानयति यजमानदेवत्यो बृहस्पतिः यजमानमेव तेजसा समर्थयति आदित्याम् बलधाम् गर्भिणीमालपदे मार्गेम् वृष्टिम् वष्ठौहे विषम् चैवास्मै राष्ट्रम् च समेति दधाति आदित्यया पूर्वया प्रजलये आदित्योत्तरया राष्ट्रयेण विषमनुबध्नाति उच्चैरादित्याया आश्रावयति उपाकुंसुमादित्ये तस्मात् राष्ट्रम् विषमति वदति गर्भिण्या विद्या भवति इन्द्रियम् मे गर्भः राष्ट्रमेवेन्द्रियाव्यकः अगर्भामारुते विद्वै मरुतः विषमेव जनिन्द्रियामकः देवासुराः संयत्तासन् ये देवाश्विनोः पूषन्वाचः सत्यकुन्दम् निधाय अनुदेनासुरानभ्यभवन् ये शुद्भ्याम् मूर्ते पुरोटासन्तासकारण्यभवन् ततो वेते वाचः सत्यमवारुन्धत यशुद्भ्याम् मूर्ते पुरोटासन्तासकारण्यर्भवति अनिलेनैव भ्यादिव्यानविभूय वाचः सत्यमवरुन्धे सरस्वते सत्यवाचेतरम् पूर्वमेवोहितम् उत्तरेणाभिगृह्णाति सवित्रे सत्यप्रसवाय पुरोटासन्तासकारम् प्रसूक्ते भूतान् प्रहिणोति आविद एता भवन्ति आविदमेवैनम् गमयन्ति अथो भूतेभ्य एव न चिन्त्यते दक्षिणासमर्ध्ये आग्नेयमष्टाकपालन्यव्रपते तस्मात् शिशिरकुरुपञ्चानाः प्राञ्चो यान्ति सौम्यम् जलम् तस्मात् व्यवसायादयन्ति सावित्रम् द्वादशकपालम् तस्मात् पुनस्ताद्यमानागम् सवित्रा विरुन्धते बालस्पत्यन्तरम् सवित्रैव विरुध्य ब्रह्मणायमानादशते वाष्टमष्टाकपालम् रूपाण्येव तेन कुर्वते वैश्वानरम् द्वादशकपालम् तस्मात् नीताघे प्रत्यञ्जः कुरु पञ्चानायान्ये सारस्वतम् चरम् गर्भवति तस्मात् प्राविशतभावाचोपजन्ति औष्णेन व्यवस्यन्ति मैत्रेण कृषन्ते वारुणेन विसृतासुरे क्षैत्रपत्येन पाचयन्ते आदित्येनादशते मासिमासेनानि नवेकंशरूप्यानीत्याहुः एवैवत्तोन्पयन्तैते अथो कल्वाहुः संवत्सरम् चेष्यतीति षडेवोर्वेद्यम् निरुद्यानि षडुत्तरेद्युः तेनैवत्तोन्पयन्ते दक्षिणोरथवाहनमाहुः पूर्वेषाम् दक्षिणा उत्तरेषाम् संवत्सरस्यैवान्तौ युनक्ति सुवर्गस्य लोकस्य समष्टै इन्द्रस्य सुषुवानस्य दशेन्द्रियम् वीर्यम् पराभवते अयत्समन्विरक्षीपते तत्फलमभवते यद्वितीयम् तद्वदनम् यत्तृतीयम् तत्कर्कन्धो यन्नस्तः स सिंहः यदक्षोः स शार्दूलः यत्कर्णयोः स वृकः यवूर्ध्वः स सोमः यावाये सासुराः त्रयाः सक्तवो भवन्ति इन्द्रियस्यावरुद्धे त्रयाणि लोमानि ऋषिमेवावरुन्धे योग्रहाः वीर्यमेवावरुन्धे नाम्नादशमी तवे पुरुषे प्राणाः नाभिर्दशमी प्राणायन्द्रियम् वीर्यम् प्राणादेवेन्द्रियम् वीर्यम् विजमान आत्मम् धत्ते शीतेन क्रीडाक्षष्पानि क्रीणाति अथवा एतदयो न हिरण्यम् यत्सीसम् न स्त्रीन पुमान् यत्क्रीमः ततो मोनसुराः यत्सौत्रामणीसमध्ये
स्वार्तीन् वा स्वादुनेत्याः सोममेवेनाम् करोति सोमोऽशुभ्याम् वक्षस्वरस्पत्यै वक्षस्वेन्द्रायुत्रान्ये वक्षस्वेत्याः एताभ्योऽप्येता देवताभ्यः पच्यते विश्वस्तकम् दृष्टा वसति विश्वाहिरात्रे क्रीतस्वमो वसति पुनादुदे परिश्रुतमिधिला पुनादिव्यावृत्ते पवित्रेण पुनादि पवित्रेण हि सोमम् पुनन्ति वारेण शुष्मदादनेत्याः वारेण हि सोमम् पुनन्ति वायुः पूतः पवित्रेणेतया पुनीयात् निर्धात्येता अधिपवितस्यैतया पुनीयात् पवितज्ञेत्तया प्राजापत्या गृह्णाति अनिरुक्तः प्रजापतिः प्रजापतेराप्त्यै येन यत्रा गृह्णाति एकथैव यजमाने वीर्यम् दधाति आश्विनम् धूम्रमानभते अश्विनौ वै देवानाम् भिरजौ ताभ्यामेवाश्वेभेषजम् करोति सारस्वतम् मेघम् वाग्वे सरस्वती वादेवैनम् भिरच्छति ऐन्द्रमिषभगुंसे तत्काय यत्पृथियोगे स्वालभेद बहिर्भास्मायन्द्रियम् वीर्यम् दध्यात् भ्रातव्यमस्मै जनयेत् एकरूपानुभते एकदैवास्मिन्निन्द्रियम् वीर्यम् दधाति तास्मै भ्रातव्यम् जनयति तैरेताम् पशूनाम् परोडाशा भवन्ति पुरोडाशाख्येते युवपुंसुरामश्विने सर्वदे वक्तेयाज्ञानभाग्ये भवतः सर्वा एव देवताः प्रीणाति ब्राह्मणम् परिक्रीणीयादुच्छेदनस्य पातारम् ब्राह्मणोऽत्याहुत्यादुच्छेदनस्य पाता यदि ब्राह्मणम् न विन्देत् अन्वेकमपायामवनयेत् सैव ततः प्रायश्चित्तिः यद्वैतोः ब्राह्मण्येर्व्यर्थम् ततस्यैतमर्थम् नानादेवत्याः पशवश्च परोडाशाश्च भवन्ति समध्यै ऐन्द्रः पशूनामुत्तमो भवति ऐन्द्रः पुरोडाशानाम् प्रथमः इन्द्रियेवास्मै समीचे दधाति पुरस्तादनो याजानाम् पुरोडाशैः प्रचलति असवो ये पुरोडाशाः पशूनेवावरुन्धे ऐन्द्रमेकादशकपालम् जपति इन्द्रियमेवावरुन्धे सावित्रम् द्वादशकपालम् प्रसोक्ते वारुणम् दशकपालम् अन्तत एव वरुणपरिजते वणपादक्षिणा उत वा एताश्वकम् सूते उताश्वतरम् उत सोम उतसुरा यत्सोक्तावणे समध्ये पादसत्पत्यम् पशुञ्च तत्समजिपविदस्यालभते ब्रह्म वै देवानाम् बृहस्पतिः ब्रह्मणैव यज्ञस्य व्यर्थमिव भवति पुरोडाशमानेव पशुर्भवति नह्येनस्य ग्रहम् गृह्णन्ति स्वमप्रतीकाः पितरस्तु प्रतेतिषुता निन्दायागम् समवनयति अचार्यः पुरुषस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति दक्षिणेन्द्रौ जुहोति आपस्वरस्य व्यावृत्ते हिरण्यमन्तराधारयति भूतामेवैनाम् जुहोति शतमानम् भवति शतायुः पुरुषस्यतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति यत्रैव शतागुणान् धारयति अन्यतथापि प्रतिष्ठित्ये पुरेण वा एतस्येन्द्रियम् वीर्यम् गच्छति एकम् सोमाधिपपदे प्रणायाभ्यानुभाग्याभिरुपतिष्ठते यदेवास्य पुरेणेन्द्रियम् वीर्यम् गच्छति तदेवावरुन्धे प्रतिष्ठते स्त्रीरेवायुतो लोके पितरः आनेव प्रीणाति अथोऽत्रेण वै यज्ञस्येन्द्रियाणि मध्वर्यहोता ब्रह्मा न उपतिष्ठन्ते यान्येव यज्ञस्येन्द्रियाणि तैरेवास्मै भेदजम् करोति अग्निष्टोमग्राहति यज्ञमुखम् वा अग्निष्टोमः यज्ञमुखमेवारभ्य सर्वमाक्रमते अथैतोऽभियज्ञस्य सुस्त्रिमुषपमानो भवति यस्त्रिमुषद्वै देवताः तानेवाप्नोति प्रजापतिष्ठतस्त्रिपुंसः तमेवाप्नोति त्रिपुंसर एतस्तोमा नाम यथा पूर्वम् यद्विदमास्तोमाः एतावान् यज्ञः यावान् पवमानाः अन्तश्रेष्ठम् वा अन्यत् यत्समाः पवमानाः
येनाशकुंसलः येन यथा पूर्वम् आत्मनैवाग्निस्तोमेन ध्नोति आत्मना पुण्यो भवति प्रजा वा उत्सानि अजोमुत्सानि यदुच्चापवत्यनुसन्दत्ते उपत्नायावयोगिरैर्प्रतिमद्भवति वाग्वै वायुः वायुदेवैजोऽभिषेकः सर्वासामेव प्रजानागुम् सूयते सर्वागेणम् प्रजाराजेति वदन्ति एतमुत्यन्तसक्षिपयित्याः आविद्या वै प्रजाः प्रजानामेवैकेन सूयते यन्निवारेते यज्ञमुखात् ये सम्भार्या अक्रन् यदा भवस्ववाचो अग्निगैः तेनैव यज्ञमुखान्यन्ते अनुष्टुप्रथमा भवति अनुष्टुतोत्तमा वाग्वा अनुष्टुगे वाचैव प्रयन्ते वाचोऽत्यन्ते उद्वगैर्भवन्ते उद्वद्वानुष्टुभो रूपम् आनष्टभो राजन्यः तस्मादुद्वगैर्भवन्ते सौज्ञनुष्टुगोत्तमा भवति स्वर्गस्य लोकस्य सन्दत्ते यो वै समादेति ऐनकम् समोपनमते यस्सामभ्ययेति पापीयान् चतुर्भानो भवति एतानि खलु वै सामानि यत्पृष्ठानि भवन्ति तैरेव समान्वैति यानि देव राजानागुम् सामानि तैरमस्मिल्लोकरुध्नोति यानि मनुष्यराजानागुम् सामानि तैरस्मिल्लोकरुध्नोति उभयोरेव लोकयोरुध्नोति देवलोके च मनुष्यलोके च एकविपुंशोऽभिगेतनीयस्योत्तमो भवति एकविपुंशक्येतमनीयस्य प्रथमः सप्तदशोदशपेजः विद्वानेकविपुंसः राष्ट्रपुंसत्वदशः विषयवेतन्मध्यतोऽभिषिच्यते तस्माद्वागेतविषाम् प्रियः योगिमध्यतोऽभिषिच्यते यद्वागेन मतो दिशोऽनुव्यास्थापयन्ति तत्सुवर्गम् लोकमभ्यारोहति इमम् लोकम् न प्रत्यवरोहेत् अधिजनम् वेयात् उद्वामाद्येत् यदेषम् प्रतिलीनस्तोमो भवति इममेव तेन लोकम् प्रत्यवरोहति असो अस्मिन्नेव लोके प्रतिष्ठत्युन्मादाय यम् वैव गता असो हरिणी यद्विग्नो भवतः आभ्यामेवैनमुभयतः परिगृह्णाति अरुणस्य वा अभिरिच्यमानस्यापः इन्द्रियम् वीर्यम् निरघ्नन् तत्सुवर्णकम् हिरण्यमभवत् यद्रुक्मवन्तर्दधाति इन्द्रियस्य वीर्यस्यानिर्घाताय शतमानो भवति सुरक्षरः पुरुषः सतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठते आयुर्वै हिरण्यम् आयुष्यादेवेनमभ्यतिक्षरन्ति तेजो वै हिरण्यम् वेदस्यादेवेनमभ्यतिक्षरन्ति वर्चो वै हिरण्यम् वर्चस्यादेवेनमभ्यतिक्षरन्ति अप्रतिष्ठितो वा एव इत्याहुः होराजसूर्येण यजति यदा वा एवेतेन द्विरात्रेण यजते अहप्रतिष्ठा अधसंवत्सरमाप्नोति यावन्ति संवत्सरस्याहोरात्राणि तावती देवस्य स्तोत्रीयाः होरात्रेष्वेव प्रतिष्ठति अग्निष्टोमः पूर्णमहद्भवति अधिरात्रमुत्तरम् तानैवाहोरात्रयोः प्रतिष्ठति पौर्णमास्याम् पूर्णमहद्भवति यष्टकायामुत्तरम् नानैवार्धमासयोः प्रतिष्ठति अमावास्यायाम् पूर्णमहद्भवति उद्दिष्टमुत्तरम् नानैव मासयोः प्रतिष्ठति असो खलु ये एव समानपक्षे पुण्याहे स्यादाः तयोः कार्यम् प्रतिष्ठित्ये अपसव्योद्विरात्रैत्याहुः वेत्ये छन्दसि गायत्रम् चत्रैष्टुभम् च जगति मन्त्रयन्ति न तेन जगति कृतेत्याहुः विजयनान्तीरवने कुर्वन्तीति यदा वा येषाहीनस्यार्थयते साह्नस्य भासवनम् अथैव जगति कृता असवसम्यः विष्णुर्वा एतद्विरात्रः एवम् विद्वान् विरात्रेण विजते एवास्मावुच्यति असोतम एवापहते अग्निष्टोमन्तराहरति अग्निः सर्वा देवताः स्वेव प्रतिष्ठति प्रथमा प्रकः समाप्तः।